सहस्रशीर्षा पुरुषाः सहस्राक्षा सहस्रपात स भूमिं विश्वतो ऋत्वाङ्ग अत्ततिष्ठद्दशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमाः अतो जायागश्च पुरुषः पादोहस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपाधुर्व उदेत्पुरुषः पादोहस्येहा भवत पुनः ततो विश्वङ्गव्यत्क्रामत शासनानशने अभि तस्माद्विराळजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद् भूमिमतो पुरः यत् पुरुषेण हविषाः देवा यज्ञमतन्वत वसन्तु अस्यासि दाज्यंहं ग्रीष्म इद्मा शरद्रवि सप्तास्यासन परिदयः श्रियः सप्ता समिधः कृता देवा यद्यज्ञन्तन्वाना अबध्नन् पुरुषन् पशुं तं यज्ञं बहिर्षि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साधार्षयच्चये तस्माज्ञात सर्वभूता सम्भूतं वृषदाज्यं पशुगस्ताश्चक्रे वायव्यान् आरण्यान् ग्रामश्चये तस्माज्ञात सर्वभूतः रुचाः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावोः जज्ञिरे तस्मात् जात अजावयः यत् पुरुषं व्यददुः कदीता व्यकल्पयन् मुखं किमस्य को बाहु का ऊरुपादा उच्यते ब्राह्मणो हस्य मुखमासीद बाहुराजान्यकृतः उरु तदस्य यद्वैश्याः पदभ्यागं शूद्रो जायत चन्द्रमा मनसो जातश्चक्षो सूर्यो अजायत मुखान्द्रीन्द्रश्च अग्निश्च प्राणद्वायुरजायत नाभ्याः आसीदन्तरिक्षं शीर्ष्णोद्यो समवर्तत पद्भ्यां भूमिर्दिशाः श्रोताः तथा लोका अकल्पयन् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् देहनाकं महिमान सचन्द यत्र पूर्वे साद्याः सन्ति देवाः श्री विष्णु सुक्त हरि ओम् अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथ्व्या सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूलमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अधाभ्यः अतो धर्माणि धारयन् विष्णोः कर्माणि पश्चत् यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सुखः तद् विष्णोः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुरा ततं तत् विप्रासो विपन्नवो जागृवास समिन्दते विष्णोर्यत् परमं पदं श्री स्वामी समर्थ। सहस्रशीर्षा पुरुषाः सहस्राक्षा सहस्रपात स भूमिं विश्वतो ऋत्वाङ्ग अत्ततिष्ठद्दशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषानो यदन्नेनातिरोहति एतावानस्य महिमाः अतो जायागश्च पुरुषः पादोहस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपाधुर्व उदेत्पुरुषः पादोहस्येहा भवत पुनः ततो विश्वङ्गव्यत्क्रामत शासनानशने अभि तस्माद्विराळजायत विराजो अधिपुरुषः स जातो